रत्नोदिसः स पुनराधेयम् पुनराधेयमा पुनराधेयमिति पुनः आधेयम् आधत्ते धत्तेयः योऽग्निम् अग्निम् चित्वा चित्वा नर्धोति अर्धोदिसः स पुनश्चितिम् पुनश्चितिम् चिनुते पुनश्चितिमिति पुनः चितिम् चिनुते यत् यत्पुनश्चितिम् पुनश्चितिम् चिनुते पुनश्चितिमिति पुनः चितिम् चिनुतरद्धि अध्या अथो अथो खलु अथोरित्यथो खल्वाहुः आहुर्ना न चेतव्या चेतव्येति इति रुद्रः रुद्रो वै वा एषः एष यत् यदग्निः अग्निर्यथा यथा व्याघ्रम् व्याघ्रगो सुप्तम् सुप्तम् बोधयति बोधयति तादृक् तादृगेव एव तत् तदथो अथो खलु अथो इत्यथो खल्वाहुः आहुर्ना चेतव्येति इति यथा यथा वसीयागोसम् वसीयागोसम् भागधेयेन भागधेयेन बोधयति भागधेयेनेति भागधेयेन बोधयति तादृक् तादृगेव एव तत् तन्मनुः मनुरग्निम् अग्निमचिनुत अचिनुतेन तेन नार्धोत् आर्धोत् सः स एताम् एताम् पुनश्चितिम् पुनश्चितिमपश्यत् पुनश्चितिमिति पुनः चितिम् अपश्यत्ताम् तामचिनुत अचिनुत तया वै वै सः सार्धोत् आर्धोद्यत् यत्पुनश्चितिम् पुनश्चितिम् चिनुते पुनश्चितिमिति पुनः चितिम् चिनुतरुद्ध्यै रुद्ध्या इत्यर्ध्यै छन्दश्चिदम् चिन्वीत छन्दश्चिदमिति छन्दः चिदम् चिन्वीत पशुकामः पशुकामः पशवः पशुकाम इति पशुकामः पशवो वै वै छन्दागोऽसि छन्दागोऽसि पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवति श्येनचितम् श्येनचितम् चिन्वीत श्येनचितमिति श्येनचितम् चिन्वीत सुवर्गकामः सुवर्गकामः श्येनः सुवर्गकाम इति सुवर्गकामः श्येनो वै वै वयसाम् वयसाम् पतिष्ठः पतिष्ठः श्येनः श्येन एव भूत्वा भूत्वा सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहाकम् लोकम् पतति पतति कङ्कचितम् कङ्कचितम् चिन्वीत कङ्कचितमिति कङ्कचितम् चिन्वीत यः यः कामयेत कामयेत शीर्षण्वानमस्मिन् शीर्षण्वानिति शीर्षण्वान् अमुष्मिन् लोके लोके स्यात्
इति शीर्षण्वान् शीर्षण्वानेव शीर्षण्वानिति शीर्षण्वान् एवामुष्मिन् अमुष्मिल्लोके लोके भवति भवत्यलजतितम् अलजतितम् चिन्वीता अलजतितमित्यलजाचितम् चिन्वीत चतुस्सेतम् चतुस्सेतम् प्रतिष्ठा कामः चतुस्सेतमिति चतुःसेतम् प्रतिष्ठा कामश्चतस्रः प्रतिष्ठा काम इति प्रतिष्ठा कामः चतस्रो दिशः दिशो दिक्षु दिक्षेव एव प्रतिष्ठति तिष्ठति प्रभुगचितम् प्रभुगचितम् चिन्वेद प्रभुगचितमिति प्रभुगाचितम् चिन्वेद भ्रातृव्यवान् भ्रातृव्यवान् भ्रातृव्यवानिति भ्रातृव्यवानो प्रणीवा एव भ्रातृव्यान् नुदते नुदत उभयतः प्रभुगम् चिन्वीत उभयतः प्रभुगमित्युभयतः प्रभुगम् चिन्वीत यः कामयेत पित्रा प्रजातान् जातान् भ्रातृव्यान् नुदेय जनिष्यमाणानिति इति प्रैव एव जातान् भ्रातृव्यान् नुदते जनिष्यमाणान् रथचक्रजितम् चिन्वीत रथचक्रजितमिति रथचक्राजितम् चिन्वेत भ्रातृव्यवान् वज्रः भ्रातृव्यवानिति भ्रातृव्यवानो वज्रो वै रथो वज्रमेव एव भ्रातृव्येभ्यः प्रहरति हरति द्रोणचितम् चिन्वीत द्रोणचितमिति द्रोणाचितम् चिन्वीतान्नकामः अन्नकामो द्रोणे अन्नकाम इत्यन्नकामः द्रोणे वै वा अन्नम् ह्रियते सयोनीत्येव सयोनीति स योनि एवान्नम् अन्नमव अवरुन्धे रुन्धे समूह्यम् चिन्वेद समूह्यमिति समूह्यम् चिन्वेद पशुकामः पशुकाम इति पशुकामः पशुमानेव पशुमानिति पशुमान् एव भवति परिचाय्यम् चिन्वेद परिचाय्यमिति परिचाय्यम् चिन्वेद ग्रामकामः ग्रामकामो ग्रामी ग्रामकाम इति ग्रामकामः ग्राम्येव एव भवति श्मशानचितम् चिन्वेत श्मशानचितमिति श्मशानचितम् चिन्वेत यः कामयेत पितृलोके पितृलोक अर्धयाम् पितृलोक इति पितृलोके अर्धयामिति इति पितृलोके पितृलोक एव पितृलोक इति पितृलोके एवर्धोति विश्वामित्रजमदग्नि वसिष्ठेन
विश्वामित्र जमदग्नि इति विश्वामित्र जमदग्नि वसिष्ठेना स्पर्धेता अस्पर्धेता गोसः स एताः एता जमदग्निः जमदग्निर्विहव्याः विहव्या अपश्यत् विहव्या इति विहव्याः अपश्यत्ताः ता उपाधत्त अधत्तताभिः ताभिर्वै वै सह स वसिष्ठस्येन्द्रियम् इन्द्रियम् वीर्यमवृणाद अवृङ्कयत् यद्विहव्या उपदधाति विहव्या इति विहव्याः उपदधातीन्द्रियम् उपदधातीत्युपदधाति इन्द्रियमेव ताभिर्वीर्यम् यजमानः यजमानो भ्रातृव्यस्य वृङ्गे होतुर्धिष्णिये धिष्णिय उपदधाति दधाति यजमानायतनम् वै यजमानायतनमिति यजमाना आयतनम् वै होता स्व एवास्मै अस्मा आयतने आयतन इन्द्रियम् आयतन इत्यायतने इन्द्रियम् वीर्यमव अवरुन्धे रुन्धे उपदधाति दधाति द्वादशाक्षरा जगति द्वादशाक्षरे द्वादश अक्षरा जगति जागताः पशवो जगत्यैव अस्मै पशूनव अवरुन्धे अष्टावष्टावन्येषु अष्टौ अन्येषु धिष्णियेषु उपदधाति अष्टाशभाः पशवः अष्टाशभा इत्यष्टाशभाः पशवः पशूनेव अवरुन्धे रुन्धे षड्मार्जालीये षड्वै ऋतवः खलु वै देवाः पितरऋतून् एव देवान् पितॄन् प्रीणाति पवस्व वाजसातय इति वाजसातये इत्यनुष्टुक् अनुष्टुप्रतिपद अनुष्टुगित्यनुष्टुक् प्रतिपद्भवति प्रतिपदिति प्रतिपद भवति तिस्रानुष्टुभः अनुष्टुभश्चतस्रः अनुष्टुभ इत्यनुष्टुभः चतुस्रो गायत्र्यः गायत्र्यो तिस्रोनुष्टुभः अनुष्टुभस्तस्मात् अनुष्टुभ इत्यनुष्टुभः तस्मादश्वः त्रिभिस्तिष्ठन् तिष्ठति यच्चतस्रो गायत्र्यः गायत्र्यस्तस्मात्
चतुरः चतुरः पदः पदः प्रतिदधत् प्रतिदधत् पलायते प्रतिदधदिति प्रतिदधत् पलायते परमा परमा वै वा एषा एषा छन्दसाम् छन्दसाम् यत् यदनुष्टुः अनुष्टुः परमः अनुष्टुगित्यनुष्टुः परमश्चतुष्टोमः चतुष्टोमस्तोमानाम् चतुष्टोम इति चतुःस्तोमः स्तोमानाम् परमः परमस्त्रिरात्रः त्रिरात्रो यज्ञानाम् त्रिरात्र इति त्रिरात्रः यज्ञानाम् परमः परमोऽश्वः अश्वः पशूनाम् पशूनाम् परमेण परमेणैव एवैनम् एनम् परमताम् परमताम् गमयति तमयत्येकविकोशम् एकविकोशमहः एकविकोशमित्येका विकोशम् अहर्भवति भवति यस्मिन् यस्मिन्नश्वः अश्व आलभ्यते आलभ्यते द्वादश आलभ्यत इत्यालभ्यते द्वादशमासाः मासाः पञ्च पञ्चर्तवः ऋतवस्त्रयः त्रय इमे इमे लोकाः लोका असौ असावादित्यः आदित्य एकविकोशः एकविकोश एषः एकविकोश इत्येका विकोशः एष प्रजापतिः प्रजापतिः प्राजापत्यः प्रजापतिरिति प्रजापतिः प्राजापत्योऽश्वः प्राजापत्य इति प्राजापत्यः अश्वस्तम् तमेव एव साक्षात् साक्षादुद्भोगी साक्षादिति साक्षात् रुद्भोति षट्वरयः षट्वरयः पृष्ठम् पृष्ठम् भवन्ति भवन्त्यन्यदन्यत् अन्यदन्यच्छन्दः अन्यदन्यदित्यन्यत् अन्यत् छन्दोऽन्ये अन्ये वै अन्ये अन्ये वा एते एते पशवः पशव आलभ्यन्ते लभ्यन्त उतेव इव ग्राम्याः ग्राम्या उतेव इवारण्याः आरण्या यत् यच्छक्वरयः शक्वरयः पृष्ठम् पृष्ठम् भवन्ति भवन्त्यश्वस्य अश्वस्य सर्वत्वाय सर्वत्वाय पार्थुरश्वम् सर्वत्वायेति सर्वात्वाय पार्थुरश्वम् ब्रह्मसामम् पार्थुरश्वमिति पार्थुरश्वम् ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवति रश्मिना रश्मिना वै वा अश्वः अश्वो यतः यत ईश्वरः ईश्वरो वै वा अश्वः अश्वो यतः अयतो प्रतिष्ठितः अप्रतिष्ठितः पराम् अप्रतिष्ठित इत्यप्रतिष्ठितः पराम् परावतम् परावतम् गन्तो परावतमिति परावतम् गन्तोर्यत् यत्पार्थुरश्मम् पार्थुरश्मम् ब्रह्मसामम् पार्थुरश्ममिति पार्थुरश्मम् ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवत्य
भवत्यश्वस्य अश्वस्य यज्ञै यज्ञै धृत्यै सङ्कृति सङ्कृत्यच्छावाकसामम् सङ्कृतीति संकृति अच्छावाकसामम् भवति अच्छावाकसाममित्यच्छावाकसामम् भवत्युत्सन्नयज्ञः उत्सन्नयज्ञो वै उत्सन्नयज्ञ इत्युत्सन्नयज्ञः वा एषः एष यत् यदश्वमेधः अश्वमेधः कः अश्वमेध इत्यश्वमेधः कस्तत् तद्वेद वेदेति इत्याहुः आहुर्यदि यदि सर्वः सर्वो वा क्रियते क्रियते न वा सर्वः सर्व इति यत् यत्सङ्कृति सङ्कृत्यच्छावाकसामम् सङ्कृतीति संकृति अच्छावाकसामम् भवति अच्छावाकसाममित्यच्छावाकसामम् भवत्यश्वस्य अश्वस्य सर्वत्वाय सर्वत्वाय पर्याप्त्यै सर्वत्वायेति सर्वत्वाय पर्याप्त्यान्तरायाय पर्याप्त्या इति पर्याप्त्यै अनन्तरायाय सर्वस्तोमः अनन्तरायायेत्यनन्तः आयाय सर्वस्तोमोऽतिरात्रः सर्वस्तोम इति सर्वस्तोमः अतिरात्र उत्तमम् अतिरात्र इत्यतिरात्रः उत्तममः उत्तममित्युतोत्तमम् अहर्भवति भवति सर्वस्य सर्वस्यात्यै आत्यै सर्वस्य सर्वस्य जित्यै जित्यै सर्वम् सर्वमेव एव तेन तेनाप्नोति आप्नोति सर्वम् सर्वम् जयति जयतीति जयति एकेन सद्गुस्थापयति सद्गुस्थापयति यज्ञस्य सद्गुस्थापयतीति संस्थापयति यज्ञस्य सन्तत्यै सन्तत्या अविच्छेदाय सन्तत्या इति सन्तत्यै अविच्छेदाय इन्द्राः अविच्छेदायेत्विच्छेदाय ऐन्द्राः पशवः पशवो ये ये मुष्कराः मुष्कराय यदैन्द्राः ऐन्द्राः सन्तः सन्तोऽग्निभ्यः अग्निभ्यः आलभ्यन्ते अग्निभ्य इत्यग्निभ्यः आलभ्यन्ते देवताभ्यः आलभ्यन्त इत्यालभ्यन्ते देवताभ्यः समगम् समगम् दधाति समगमिति समगम् दधात्याग्नेयैः आग्नेयैस्तृष्टुभः तृष्टुभो याज्यानुवाक्याः याज्यानुवाक्याः कुर्यात् याज्यानुवाक्या इति याज्या अनुवाक्याः कुर्याद्यत् यदाग्नेयैः आग्नेयैस्तेन तेनाग्नेयाः आग्नेयायत् यत्तृष्टुभः तृष्टुभस्तेन तेनैन्द्राः ऐन्द्राः समृद्ध्यै समृद्ध्येन समृद्ध्या इति समृद्ध्यै न देवताभ्यः देवताभ्यः समगम् समगम् दधाति समगमिति समगम्
ददाति वायवे वायवे नियत्वते नियुत्वते तु परम् नियुत्वत इति नियुत्वते तु परमा आलभते लभते तेजः तेजोऽग्नेः अग्नेर्वायुः वायुस्तेजसे तेजस एषः एष आलभ्यते लभ्यते तस्मात् यद्रियङ् वायुः वायुर्वाति वाति तद्रियङ् अग्निः अग्निर्दहति दहति स्वमेव एव तत्तेजः तेजो नो अन्वेति एति यत् यन्न न नियुत्वते नियुत्वते स्यात् नियुत्वत इति नियुत्वते स्यात् उन्माद्येद्यजमानः यजमानो नियुत्वते नियुत्वते भवति नियुत्वत इति नियुत्वते भवति यजमानस्यानुन्मादाय अनुन्मादाय वायुमती अनुन्मादायेत्युनुतो मादाय वायुमती श्वेतमती वायुमती इति वायुमती श्वेतवती याज्यानुभाग्ये श्वेतवती श्वेतवती याज्यानुभाग्ये भवतः याज्यानुभाग्ये इति याज्यानुभाग्ये भवतः सतेजस्त्वाय सतेजस्त्वाय हिरण्यगर्भः सतेजस्त्वायेति सतेजः त्वाय हिरण्यगर्भः सम् हिरण्यगर्भ इति हिरण्यगर्भः समवर्तत अवर्तताग्रे अग्र इति इत्याधारम् आधारमित्याधारम् आधारयति धारयति प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वै हिरण्यगर्भः हिरण्यगर्भः प्रजापतेः हिरण्यगर्भ इति हिरण्यगर्भः प्रजापतेरनुरूपत्वाय प्रजापतेरिति प्रजापतेः अनुरूपत्वाय सर्वाणि अनुरूपत्वायेत्यनुरूपत्वाय सर्वाणि वै वा एषः एष रूपाणि रूपाणि पशूनाम् प्रति प्रत्या आलभ्यते लभ्यते यत् यच्छ्वशृणः श्वशृणस्तद् तत्पुरुषाणाम् पुरुषाणागो रूपम् यत् यत्तोपरः तोपरस्तद् तदश्वानाम् अश्वानाम् यत् यदन्यतोदन् अन्यतोदम् तत् अन्यतोदन्नित्यन्यतः तन्नो तद्गवाम् गवाञ्यत् यदव्याः अव्या इव शभाः शभास्तत् तदवीनाम् अवीनाञ्यत् यदजः अजस्तत् तदजानाम् अजानाम् वायुः वायुर्वै वै पशूनाम् प्रियम् धाम यत् यद्वायव्यः वायव्यो भवति एकमेव एवैनम् अभिसञ्जानानाः पशवः इति सञ्जानानाः पशव उपतिष्ठन्ते वायव्यः कार्या प्राजापत्या
प्रजापत्या इति प्राजापत्याः इत्याहुः आहुर्यत् यद्वायव्यम् वायव्यम् कुर्यात् कुर्यात् प्रजापतेः प्रजापतेर्यात् प्रजापतेरिति प्रजापतेः याद्यत् यत्प्राजापत्यम् प्राजापत्यम् कुर्यात् प्राजापत्यमिति प्राजापत्यम् कुर्यात् वायोः वायोर्यात् याद्यत् यद्वायव्यः वायव्यः पशुः पशुर्भवति भवति तेन तेन वायोः वायोर्न नैति एति यत् यत्प्राजापत्यः प्राजापत्यः पुरोडाशः प्राजापत्य इति प्राजापत्यः पुरोडाशो भवति भवति तेन तेन प्रजापतेः प्रजापतेर्न प्रजापतेरिति प्रजापतेः नैति एति यत् यद्वादशकपालः द्वादशकपालस्तेन द्वादशकपाल इति द्वादशकपालः तेन वैश्वानरान् वैश्वानरान्न नैति एत्याज्ञा वैष्णवम् आज्ञा वैष्णवमेकादशकपालम् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपति वपति दीक्षिष्यमाणः दीक्षिष्यमाणोऽग्निः अग्निः सर्वाः सर्वा देवताः देवता विष्णुः विष्णुर्यज्ञः यज्ञो देवताः देवताश्च चैव एव यज्ञम् यज्ञम् च आरभते रभतेऽग्निः अग्निरवमः अवमो देवतानाम् देवतानाम् विष्णुः विष्णुः परमः परमो यत् यदाज्ञा वैष्णवम् आज्ञा वैष्णवमेकादशकपालम् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालम् निर्वपति एकादशकपालमित्येकादशकपालम् निर्वपति देवताः निर्वपतीतिः भवति देवता एवोभयतः उभयतः परिगृह्य परिगृह्य यजमानः परिगृह्येति परिगृह्य यजमानो वा अवरुन्धे रुन्धे पुरोडाशेन पुरोडाशेन वै देवाः देवा अमुष्मिन् अमुष्मिन्लोके लोकार्धवन् आर्धवन् चरुणा चरुणास्मिन् अस्मिन् यः यः कामयेत कामयेतामुष्मिन् अमुष्मिन्लोके लोकार्धयाम् अर्धयामिति इति सः स पुरोडाशम् पुरोडाशम् कुर्वीत कुर्वीतामुष्मिन् अमुष्मिन्नेव एव लोके लोकार्धोति अर्धोति यत् यदष्टाकपालः अष्टाकपालस्तेन अष्टाकपाल इत्यष्टाकपालः तेनाग्नेयः आग्नेयो यत् यत्त्रिकपालः त्रिकपालस्तेन त्रिकपाल इति त्रिकपालः तेन वैष्णवः वैष्णवः समृद्धि समृद्धेयः समृद्ध्या इति समृद्धि यः कामयेत कामयेतास्मिन्
लोके लोकवर्धयाम् अर्धयामिति इति सः स चरुम् कुर्वीताग्नेः अग्नेर्घृतम् तस्मात् चरुः कार्योऽस्मिन्नेव लोके लोकवृद्धोति अर्धात्यादित्यः आदित्यो भवति इयम् वै वा अदितिः अस्यामेव एव प्रतिष्ठति तिष्ठत्यथो अथो अस्याम् अथो इत्यथो अस्यामेव एवाधियज्ञम् तनुते यः यो वै संवत्सरमुख्यम् संवत्सरमिति संवत्सरम् मुख्यमभूत्वाग्निम् चिनुते यथा सामी गर्भो अवपद्यते तादृक् अवपद्यत इत्यवपद्यते तादृगेव एव वैश्वानरम् द्वादशकपालम् पुरस्तात् द्वादशकपालमिति द्वादशकपालम् पुरस्तान्निः निर्ववेत् संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निर्वैश्वानरः वैश्वानरो यथा संवत्सरमात्मा संवत्सरमिति संवत्सरम् आत्वाकारे श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिना